भवतां समक्षे स्वविचारं प्रकटयामि। भवतां समक्षे स्वविचारं प्रकटयामि। शीर्षकः मनुष्यस्य जीवनं वेदानुकूलं भवेत्। मम माता श्रीमती लक्ष्या देवी सर्वदा कथयति यत् यदा मनुष्यः ईशस्य ध्यानं चिन्तनं च त्यजति तदा तस्य मनसि पापम् आयाति। ईशस्य चिन्तनेन मनुष्यस्य जीवनं पवित्रं भवति, लेकिन कदापि न विचार्यति यत् परमात्मा मम जीवनं किमर्थम् अददात्। मनुष्यः सदैव सोचयेत् यत् वयं जनाः कदापि पापं कार्याणि कदापि न कुर्यासम्, लेकिन मनुष्याः कुर्वन्ति। प्रत्येक मनुष्यः जानाति यत् परमात्मा मम जीवनं पुनीतं कृत्वा प्रेषयत्। पुनरपि मनुष्यः पापं करोति। ये जनाः पापं कर्माणि कुर्वन्ति, ये जनाः पापकर्माणि कुर्वन्ति तेषां जीवनं नरकवत् भवति। मम नाम डॉक्टर रवींद्र कुमार शास्त्री सोमा अस्ति। अहमपि सदैव कथयामि यत् यस्य जीवनं वेदानुकूलं नास्ति तस्य जीवनं व्यर्थं भवति। ये मनुष्याः पापकर्माणि कुर्वन्ति ते मनुष्याः पूर्वमेव सोचयन्तु विचारयन्तु वा ते मनुष्याः कदापि पापं कर्माणि न करिष्यन्ति। मम ग्रामः श्रीखिण्डी पत्रालयः वह च जनपदः लखीसरायः प्रान्तः बिहार वर्तते। अहमपि सदैव बोधयामि यत् अशुभ कार्याणि ये जनाः कुर्वन्ति ते जनाः स्वजीवनं नरकं प्रति नयन्ति। मनुष्यस्य जीवनम् अत्यन्तं पुनीतं वर्तते, लेकिन मनुष्यः स्वभावेन निष्क्रियम् अस्ति। ये मनुष्याः वेदानां मार्गेषु चलन्ति ते जनाः सत्वरं पापो कर्माणि न कुर्वन्ति। अकस्मात् जनेभ्यः पापं कर्माणि भावयन्तु तर्हि ते कर्मसु पश्चात्तापं कुर्वन्ति। अस्माकं जीवनम् अति पुनीतम् अस्ति। वयम् अनेन जीवनेन सर्वदा शुभकार्याणि कुर्यासम्। मनुष्यस्य जीवनं चरित्रस्य अत्यधिकं महत्त्वं वर्तते। ते मनुष्याः पापं कर्माणि कुर्वन्ति तेषां जीवनं नरकं भवति। पापकर्माणि नरकस्य द्वारं विद्यते, शुभकार्याणि स्वर्गस्य द्वारं वर्तते। ये मनुष्याः शुभकार्याणि कुर्वन्ति तेषां जीवनं स्वर्गवत् वर्तते। स्वर्गः नरकः चैत्रव वर्तते। ये जनाः स्वजीवने शुभकार्याणि कुर्वन्ति तेषां जीवनं स्वर्गवत् अस्ति। ये मनुष्याः शुभकार्याणि न कुर्वन्ति तेषां जीवनं नरकवत् भवति। एकदा यस्य मनुष्यस्य जीवनं पतति समाजस्य जनाः
तमोपेक्षया दिष्टया पश्यन्ति। अनेन सिद्धं भवति यत् मनुष्यस्य जीवने चरित्रस्य महत्त्वं विद्यते। मनुष्यस्य जीवनं वेदानुकूलं भवेत् तदा अपि स्वः पापकर्मेभ्यः सुरक्षितं भवितुं शक्नोति। अतः मनुष्यस्य जीवनं वेदानुकूलम् अवश्यमेव भवेत्। किन्तु सम्प्रति केऽपि मनुष्याः नैव विचारयन्ति यत् मम जीवनं किमस्ति। यस्य जीवने परोपकारस्य भावना न वर्तते तेषां जीवनं निरर्थकं वर्तते विद्यते। यतः सर्वे मनुष्याः बोधयन्ति विचारयन्ति यत् मम जीवनं पवित्रं पुनीतं वा भवेत्, किन्तु अधिकांशतः मनुष्याः पवित्र कार्याणि कर्तुं न वाञ्छन्ति। ये मनुष्याः सोचन्ति बोधयन्ति यत् मम जीवनं शुभ कार्यार्थम् अस्ति, ते जनाः शुभ कार्याणि कुर्वन्ति। यतः मनुष्यस्य जीवनं वेदानुकूलम् अवश्यमेव भवेत्। यस्य जीवनं वेदानुकूलं नास्ति तेषां जीवनं नरकवत् वर्तते। यतः सर्वान् मनुष्यान् यहं कथयामि, ये जनाः शुभ कार्याणि न कुर्वन्ति तेषां जीवनं नरकवत् वर्तते। यतः सर्वेषां जनानां जीवनं वेदानुकूलम् अवश्यमेव भवेत् इति ओम।